विंशतिदशकं दशकं 20 ऋषभयोगीश्वर चरितम्। प्रियव्रतस्य प्रियपुत्रभूतात् आग्निध्रराजादुदितो हि नाभिः त्वां दृष्टवानिष्टदम् इष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्मा अभीष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञस्वतुल्यं सुतमर्थ्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधा बर्हिषि विश्वमूर्ते नाभिप्रियायाम् अथ मेरुदेव्यां त्वमंशतो भूः ऋषभाभिधानः अलोकसामान्यगुणप्रभाव प्रभाविता शेषजनप्रमोदः त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पदन्ते इन्द्रस्त्वदुत्कर्षकृतादमर्षात् ववर्षनास्मिन्न जनाभवर्षे यदा तदा त्वं निजयोगशक्त्या स्ववर्षमेनत् व्यदधासु वर्षम् जितेन्द्रदत्तां कमनीं जयन्तीम् अथोद्वहन्नात्मरताशयोऽपि अजीजनस्तत्र शतं तनूजां येषां क्षितीशो भरतोऽग्रजन्मा न वा भवन् योगिवरा नवान्ये त्वपालयन् भारतवर्षखण्डान् सैकात्वशीतिस्तव शेषपुत्राः तपोबलाद्भूसुरभूयमीयुः उक्त्वा सुतेभ्योऽत मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गं स्वयं गतः पारमहंस्यवृत्तिम् अधा जडोन्मत्तपिशाचचर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचारकृत्स्नां महीमहीनात्मरसाभिलीनः शयोव्रतङ्गो मृगकाकचर्यां चिरं चरन्नाप्यपरं स्वरूपं दवाहृताङ्गः कुटकाचले त्वं तापान् ममापाकुरुवातनाथ। ॐ श्री हरये नमः। सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। नारायण अखिल गुरो भगवन् नमस्ते।